वक्ष्ये प्रह्लादेनोदितम् पुरा सर्वरक्षाकरम् पुण्यम् सर्वोपद्रवनाशनम् स्वाहा सर्वसम्पत्करम् चैव स्वर्गमोक्षप्रदायकम् ध्यात्वा नृसिंहम् देवेशम् हेमसिंहासनस्थितम् स्वाहा विवृत्तास्यम् त्रिनयनम् शरदिन्दुसमप्रभम् लक्ष्म्यालिङ्गितवामाङ्गम् विभूतिनिरुपाश्रितम् स्वाहा चतुर्भुजम् कोमलाङ्गम् स्वर्णकुण्डलशोभितम् श्रिया सुशोभितोरस्कम् रत्नकेयूरमुद्रितम् स्वाहा काञ्चनसङ्काशम् पीतनिर्मलवाससम् इन्द्रादिसुरमौलिष्टस्फुरन्माणिक्यदीप्तिभिः स्वाहा विराजितपदद्वन्द्वम् शङ्खचक्रादिहेतिभिः गरुत्मता च विनयात् स्तूयमानम् मुदान्वितम् स्वाहा कमलसंवासम् कृत्वा लुकवचम् पठे नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः स्वाहा सर्वगोपिस्तम्भवासः फालम् मे रक्षतु ध्वनिम् नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्वाहा मे पातु नृहरिः मुनिवर्यस्तुतिप्रियः नासम् मे सिंहनासस्तु मुखम् लक्ष्मीमुखप्रियः स्वाहा सर्वविद्याधिपः पातु नृसिंहो रसना मम वक्त्रम् पात्विन्दुवदनम् सदा प्रह्लादवन्दितः स्वाहा पातु मे कण्ठम् स्कन्धौ भूवधरार्थकृत् दिव्यास्त्रशोभितभुजो नृसिंहः पातु मे भुजौ स्वाहा करौ मे देववरदौ नृसिंहः पातु सर्वतः हृदयम् योगिसाध्यश्च निवासम् पातु मे हरिः स्वाहा पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिम् मे पातु प्रहरिः स्वनाभिः ब्रह्मसंस्तुतः स्वाहा ब्रह्माण्डकोटयः कट्याम् यस्यासौ पातु मे कटिम् गुह्यम् मे पातु गुह्यानाम् मन्त्राणाम् गुह्यरूपतिः स्वाहा मनोभवः पातु जानुनीनररूपधृक् जङ्घे पातु धराभारहर्तायो सौर्यकेसरि स्वाहा सुरराज्यप्रदः पातु पादौ मे गृहरीश्वरः सहस्रशीर्षा पुरुषः पातु मे सर्वशस्तनम् स्वाहा पूर्वतः पातु महावीराग्रजोभितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ स्वाहा पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्याम् सौम्याम् भीषणविग्रहः स्वाहा
तारकः संसारभयतः पातु मृत्योर्मृत्युर्मृगेसरी स्वाहा गर्जन्तम् गर्जयन्तम् निजभुजपटलम् स्फोटयन्तम् हरन्तम् गर्जन्तम् गर्जयन्तम् निजभुजपटलम् स्फोटयन्तम् हरन्तम् स्वाहा दिव्यन्तम् तापयन्तम् दिविभुविदितिजम् क्षेपयन्तम् क्षिपन्तम् दिव्यन्तम् तापयन्तम् दिविभुविदितिजम् क्षेपयन्तम् क्षिपन्तम् स्वाहा क्रन्दन्तम् रोषयन्तम् दिशि दिशि सततम् संहरन्तम् हरन्तम् क्रन्दन्तम् रोषयन्तम् दिशि दिशि सततम् संहरन्तम् हरन्तम् स्वाहा वीक्षन्तम् घूर्णयन्तम् करनिकरशतैर्दिव्यसिंहम् नमामि वीक्षन्तम् घूर्णयन्तम् करनिकरशतैर्दिव्यसिंहम् नमामि स्वाहा